श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। देवो नः शुभमातनोतु दशधा निर्वर्तयन् भूमिकाम् रङ्गे धामनिलब्धनिर्भररसैरध्यक्षितो भावुकैः यद्भावेषु पृथग्विधेष्वनुगुणान् भावान् स्वयं बिभ्रति यद्धर्मैरिह धर्मिणी विहरते नानाकृतिर्नायिका निर्मग्नश्रुतिजालमार्गणदशादत्तक्षणैर्वीक्षणैः अन्तस्तन्वदिवारविन्दगहनान्यौदन्वतीनामपाम् निष्प्रत्यूहतरङ्गरिङ्खणमिथः प्रत्यूढपाथश्चटा डोलारोह सदोहलम् भगवतो मात्स्यं वपुः पातु नः। अव्यासुर्भुवनत्रयीमनिभृतम् कण्डूयनैरद्रिणा निद्राणस्य परस्य कूर्मवपुषो निःश्वासवातोर्मयः यद्विक्षेपणसंस्कृतोदधिपयप्रेङ्खोळपर्यङ्किका नित्यारोहणनिर्वृतो विहरते देवः सहैव श्रिया गोपायेदनिशं जगन्ति कुहना पोत्री पवित्रीकृता ब्रह्माण्डः प्रलयोर्मिघोष गुरुभिर्घोरारवैर्घुर्घुरैः यद्दंष्ट्रागुरकोटिकाढघटना निष्कम्पनित्यस्थितिः ब्रह्मस्तम्भमसौ दसौ भगवती मुस्तेव विश्वम्भरा प्रत्यादिष्टपुरातनप्रहरणग्रामः क्षणम् पाणिजैः अव्यात्रीणि जगन्त्यकुण्ठमहिमा वैकुण्ठकण्ठीरवः यत्रादुर्भुवनादवन्द्यजठरा यादृच्छिकाद्वेधसाम् या काचित् सहसा महासुरगृहस्थूणा पितामह्यभूत् व्रीडाविद्धपदान्यदानवयशो नासीरधाटीभट स्त्रय्यक्षम् मकुटम् पुनर्नवतु न स्त्रैविक्रमो विक्रमः यत्प्रस्तावसमुच्छ्रितध्वजपटी वृत्तान्तसिद्धान्तिभिः श्रोतोभिः सुरसिन्धुरष्टसुदिशासौदेषु दोधूयते क्रोधाग्निम् जमदग्निपीडनभवम् सन्तर्पयिष्यन् क्रमात् अक्षत्रामिह सन्ततक्षय इमाम् त्रिसप्तकृत्वः क्षितिम् दत्त्वा कर्मणि दक्षिणाम् क्वचनतामास्कन्द्य सिन्धुम् वसन् अब्रह्मण्यमपाकरोतु भगवान् ब्रह्मकीटम् मुनिः पारावारपयो विशोषणकलापारीणकालानल ज्वालाजालविहारहारिविशिखव्यापारघोरक्रमः सर्वावस्थसकृत्प्रपन्नजनता संरक्षणैकव्रती धर्मो विग्रहवानधर्मनिरतिम् धन्वी सतन्वीतनः फर्कत्कौरवपट्टणप्रभृतयः प्रास्तप्रलम्बादयः तालाङ्कस्य तथा विधा विहृतयस्तन्वन्तु भद्राणिनः क्षीरम् शर्करयेन याभिरपृथग्भूताः प्रभूतैर्गुणैः आकौमारकमस्वदन्त जगते कृष्णस्य ताः केलयः नाथायैव नमः पदम् भवतु नः चित्रैः चरित्रक्रमैः भूयोभिर्भुवनान्यमूनि कुहना गोपाय गोपायते कालिन्दीरसिकाय कालियमणिस्थारस्फटा वाटिका रङ्गोत्सङ्गविशङ्कचङ्क्रमथुरा पर्याय चर्यायते भाविन्या दशया भवन्निह भवध्वंसाय नः कल्पताम् कल्की विष्णुयशः सुतः कलिकथा कालुष्यकूलङ्कषः निःशेषक्षतकण्टके क्षितितले धाराजलौघैर्ध्रुवम् धर्मम् कार्तयुगम् प्ररोहयति यन्निस्त्रंशधाराधरः इच्छामीन विहार कच्छप महापोत्रिण्यदृच्छाहरे रक्षा वामनरोष राम करुणा काकुत्सहेलाहलिन् क्रीडावल्लभकल्कवाहन दशा कल्किन्निति प्रत्यहम् जल्पन्तः पुरुषाः पुनन्ति भुवनम् पुण्यौघपण्यापनाः विद्योधन्वति वेङ्कटेश्वर कवौ जातम् जगन्मङ्गलम् देवेशस्य दशावतार विषयम् स्तोत्रम् विवक्षेतयः वक्त्रे तस्य सरस्वती बहुमुखी भक्तिः परा मानसे
शुद्धिः कापि तनौ दिशासु दशसु ख्यातिः शुभा जृम्भते